శ్రీ వారు హలసి క్షేత్రం కర్ణాటక భూమికి సంబంధించిన సమస్యలకు అత్యద్భుతమైన పరిష్కారం శ్రీ వారి ఆరాధన ఇల్లు కట్టుకోవాలనే కోరిక ప్రతి ఒక్కరికి ఉంటుంది కానీ అనేక కారణాల చేత సొంత ఇంటికలను కుదరకపోవచ్చు సొంత ఇల్లు ఒక్కటే కాదు స్థలాలు భూములు ఇళ్ళు కొనాలన్నా అమ్మాలన్న అడ్డంకులు తొలగి తొలగడానికి ప్రతిరోజు పూజలో భాగంగా ఈ స్తోత్రాన్ని ఈ స్తోత్రాన్ని కూడా నేర్చుకొని ఈ స్తోత్రమును రోజు తొమ్మిది సార్లు మండలం రోజులు పఠించాలి श्रीभूवरहस्तोत्रं ऋषयसु जितं जितं ते जितयज्ञभावनात्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमदत्तेषु निलिल्युराध्वराः तस्मै नमः कारणसुकराय ते वैतं ननु दुष्कृतात्मानां दुर्दर्शनं देव यदध्वरात्मकं छन्धांसि यस्य त्वचित् बर्हिरोमसाध्यं घ्रिषु चातुरो चातुर्होत्रं सुक्रुण्डा आसीस्वईशनाशयो ऋडोदरे चमसाः कर्णरन्ध्रे प्रासित्रमास्ये ग्रसने ग्रहास्तु ते यच्छर्वणं ते भगवन् भगवन्नग्निहोत्रं दीक्षान्नुजन्मापसदः शिरोधरम् यणीयो दयनीयदंशः जिह्वा प्रवृत्या प्रवर्गस्य प्रवृद्धत्यस्तव शीर्षकं क्रतोः सभ्यावसध्यं चितयोऽसवो हि सोमस्तुरेतः सवनास्यवस्थितिः संस्थाविभेदास्तव देवधावतः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिस्तिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मधेयानुभाविता ज्ञानाय विद्या गुरवे नमो नमः दंशाग्रकोट्या भगवन्त्वया धृता विराजते भूधरा भूस्व भूधरा यथा वनान्निस्सरतो दताधृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरम् भूमण्डले नाथ तदाद्वितेन ते ना चकास्तिशृङ्गोढनेन भूयसा कुलाचलेन्द्रस्य ध विभ्रमः संस्थापयोनां संस्थापयैनां जगतां चतुस्थशां लोकाय पत्नीमसि मातरं पिता विधेमचास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्नि स्वतेज्ञोऽग्निवारणावधाः कः श्रद्धीतान्यतमस्तव प्रभो रसां गताया भुव उद्विवहबन् न विस्मयोऽसौ त्वयि विश्वविस्मये व्यो मा यद्मेदं ससृजेति विस्मयं विधुन्मता वेदमयं निजं वपुः उज्जनस्तपहान् सत्यनिवासिनो वयं सता शिखोद्धूतशिवाम्बुबिन्दुभिः युज्यमानाः भृशमीशपाविताः स वैभतभ्रष्टमतिस्तवैशते यः कर्मणां पारमा पारकर्मणः गुणयोगमोहितं विश्वं समस्तं भगवन्निधेहिशम् इति श्रीमद्भगवते महापुराणे तृतीयस्कन्धे श्रीवराः प्रादुर्भावो नाम त्रयोदशोऽध्यायः सम्पूर्णम्